श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। अभीतिरिहयज्जुषां यदवधीरिदानां भयं भयाभयविधायिनो जगति जन्निदेशे स्थिताः। तदेतदतिलङ्घितद्रुहिण शम्भुशक्रादिकं रमासखमधीमहे किमपि रङ्गधुर्यं महः। अभीतिरिहयज्जुषां यदवधीरितानां भयं भजाभजविधायिनो जगति जन्निदेशे स्थिताः। तदेतदतिलङ्घितद्रुहिण शम्भुशक्रादिकं रमासखमधीमहे किमपि रङ्गधुर्यं महः। दयाशिशिरिताशया मनसि मे सदा जागृयुः। श्रियाद्युषितवक्षसश्रुतमरुद्वृथा सैकताः। जगद्धुरितघस्मरा जलदिडिम्बडम्बस्पृशः। सकृत्प्रणतरक्षणः प्रथितसंविदः संविदः। यदद्यमितबुद्धिना बहुलमोहभाजा मया गुणग्रथितकायवाङ्मनसवृत्तिवैचित्र्यतः। अतर्किकहिताहितक्रमविशेषमारभ्यते तदप्युचितमर्चनं परिगृहान रङ्गेश्वर। मरुत्तरणिपावकत्रिदशनाथकालादयः सकृत्यमधिकुर्वते त्वदपराधतो बिभ्यतः। महत्किमपि वज्रमुद्यतमिवेति यच्छ्रूयते तरत्यनघतद्भयं ययिगतावकस्तावकः। भवन्तमिह यस्वधीनियत चेतनाचेतनम् पनायति नमस्यति स्मरति वक्ति पर्येति वा। गुणङ्कमपि वेत्ति वा तव गुणेश गोपायितुः। कदाचन कुतश्चन क्वचन तस्य न स्याद्भयम्। स्थिते मनसि विग्रहे गुणिनि धातु साम्ये सति स्मरेदखिलदेहिनं ययिह जातु चित्त्वामजम्। तयैव खलु सन्धया तमथ दीर्घनिद्रावशम् स्वजं विहितसंस्मृतिर्नजसि धामनैश्रेयसम्। प्रमादयितरङ्गभूरमणकृष्णविष्णो हरे त्रिविक्रमजनार्दन त्रियुगनाथ नारायण। इतीव सुबधानि यः पठति नामधेयानि ते न तस्य यमवश्यता नरकपातभीतिः कुतः। कदाचिदपि रङ्गभूरसिक यत्र देशे वशी त्वदेकनियताशजस्त्रिदश वन्दितो वर्तते। तदक्षततपोवनं तव च राजधानी स्थिरा सुखस्य सुखमास्पदं सुचरितस्य दुर्गं महत्। त्रिवर्गपथवर्तिनां त्रिगुणलङ्घनोद्योगिनां द्विषत्प्रमथनार्थिनामपि च रङ्गदृश्योदयाः। स्खलत्समयकातरीहरणजागरूकाः प्रभो करग्रहणदीक्षिताः कयिव तेन दिव्या गुणाः। बिभेति भवभृत्प्रभो त्वदुपदेशतीव्रौषधात् कदध्वरसदुर्विषे बलिशभक्षवत्प्रीयते। अपथ्यपरिहारधी विमुखमित्थमाकस्मिकी तमप्यवसरे क्रमादवति वत्सला त्वद्दया। अपार्थ इति निश्चितप्रहरणादियोगस्तव स्वयं वहसि निर्भयस्तदपि रङ्गपृथ्वीधर। स्वरक्षणमिवाभवत्प्रणत रक्षणं तावकम् यदार्थ परमार्थविन्निजतमन्तरात्मेति ते लघिष्ठसुखसङ्गदैः स्वकृतकर्मनिर्वर्तितैः कळत्रसुतसोदरानुचरबन्धुसम्बन्धिभिः धनप्रभृतिकैरपि प्रचुरभीतिभेदोत्तरैः न बिभ्रति धृतिं प्रभो त्वदनुभूतिभोगार्थिनः। न वक्तुमपि शक्यते नरकगर्भवासादिकम् वपुश्च बहुधातुकं निपुणचिन्तने तादृशम्। त्रिविष्टपमुखं तथा तव पदस्य देदीपतः किमत्र न भयास्पदं भवति रङ्गपृथ्वीपते। भवन्ति मुखभेदतो भयनिदानमेव प्रभो। शुभाशुभविकल्पिता जगति देशकालादयः इति प्रचुरसाद्वसे मयि दयिष्यसे त्वं न चेत् कयित्थमनुकम्पिता त्वदनुकम्पनीयश्च कः। सकृत्प्रपदनस्पृशामभयदाननित्यौरती न च द्विरभिभाषसे त्वमिति विश्रुतस्वोक्तितः। यथोक्तकरणं विदुस्तव तु यातु धानादयः कथं वितथमस्तु तत्कृपणसार्वभौमे मयि। अनुक्षणसमुत्थिते दुरितवारिधौ दुस्तरे यदि क्वचन निष्कृतिर्भवति सापि दोषाविला तदित्थमगतौ मयि प्रतिविधानमाधीयताम्। स्वबुद्धिपरिकल्पितं किमपि रङ्गधुर्यत्वया विषादबहुलादहं विषयवर्गदो दुर्जयात्। बिभेमि वृजिनोत्तरस्त्वदनुभूतिविच्छेदतः मया नियतनाथवानयमिति त्वमर्थापयन्। दयाधन जगत्पते दयितरङ्गसंरक्ष माम्। निसर्गनिरनिष्टता तव निरंहसः श्रूयते ततस्त्रियुगसृष्टिवद्भवति संहृतिः क्रीडितम्। तथापि शरणागतप्रणयभङ्गभीतो भवान् मदिष्टमिह यद्भवेत् किमपि मास्मतज्जीहपत्। कयादुसुतवायसद्विरदपुङ्गवद्द्रौपदी विभीषणभुजङ्गमव्रणगणाम्बरीषादयः भवत्पदसमाश्रिता भयविमुक्तिमापुर्यथा लभेम हि तथा वयं सपदि रङ्गनाथत्वजा। भयं शमय रङ्गधाम्यनितराभिलाषस्पृशाम् श्रियं बहुलय प्रभो श्रितविपक्षमुन्मूलय। स्वयं समुदितं वपुस्तव निशामयन्तः सदा वयं त्रिदश निर्वृतिं भुवि मुकुन्द विन्देमहि। श्रियः परिवृढे त्वयि श्रितजनस्य संरक्षके सदद्भुतगुणो दधाविति समर्पितोऽयं भरः। प्रतिक्षणमतः परं प्रथय रङ्गधामादिषु प्रभुत्वमनुपाधिकं प्रथितहेतिभिर्हेतिभिः। कलिप्रलिधिलक्षणैः कलितशाक्यलोकायतैः तुरुष्कयवनादिभिर्जगति जृम्भमानं भयम्। प्रकृष्टनिजशक्तिभिः प्रसभमायुधैः पञ्चभिः क्षितित्रिदशरक्षकैः क्षपय रङ्गनाथ क्षणात्। दितिप्रभवदेहभिद्दहन सोमसूर्यात्मकम् तमः प्रमथनं प्रभो समुदितास्त्रबृन्दं स्वतः। स्ववृत्तिवशवर्तितत्रिदशवृत्तिचक्रं पुनः प्रवर्तयतु धाम्नि ते महति धर्मचक्रस्थितिम्। मनुप्रभृतिमानिते महति रङ्गधामादिके धनुप्रभवदारुणैर्दरमुदीर्यमानं परैः। प्रकृष्टगुणकश्रिया वसुधया च सन्धुक्षितः प्रयुक्तकरुणो दधिः प्रशमय स्वशक्त्या स्वयम्। भुजङ्गमविहङ्गमप्रवरसैन्यनाथाः प्रभो तथैव कुमुदादयो नगरगोपुरद्वारपाः। अचिन्त्य बलविक्रमास्त्वमिव रङ्गसंरक्षकाः जितं त इति वादिनो जगदनुग्रहे जाग्रतु। विधिस्त्रिपुरमर्दनस्त्रिदश पुङ्गवः पावकः यमः प्रभृतयोऽपि यद्विमतरक्षणेन क्षमाः। रिरक्षिषति यत्र च प्रतिभयं न किञ्चित् क्वचित् स नः प्रतिभटान् प्रभो शमय रङ्गधामादिषु। सकैढबतमो रविर्मधुपरागझञ्झामरुत् हिरण्यगिरिदारणस्त्रुटितकालनेमिद्रुमः। किमत्र बहुणा भजद्भवभयोधिमुष्टिन्धयः त्रिविक्रमभवत्क्रमः क्षिपतु मंशुरङ्गद्विषः। यतिप्रवरभारतीरसभरेण नीतं वयः प्रफुल्लफलितं शिरः परमिह क्षमं प्रार्थये। निरस्तरिपुसम्भवे क्वचन रङ्गमुख्ये विभो परस्परहितैषिणां परिसरेषु मां वर्तय। यतिप्रवरभारती रसभरेण नीतं वयः प्रफुल्लफलितं शिरः परमिह क्षमं प्रार्थये। निरस्तरिपुसम्भवे क्वचन रङ्गमुख्ये विभो परस्परहितैषिणां परिसरेषु मां वर्तय। प्रबुद्धगुरुवीक्षणः प्रथितवेङ्कटेशोद्भवाम् इमामभयसिद्धये पठत रङ्गभर्तुस्तुतिम्। भयं त्यजत भद्रमित्यभिदधत्सवः केशवः स्वयं घनघृणानिधिर्गुणगणेन गोपायति। प्रबुद्धगुरुवीक्षणः प्रथितवेङ्कटेशोद्भवाम् इमामभयसिद्धये पठत रङ्गभर्तुस्तुतिम्। भयं त्यजत भद्रमित्यभिदधत्सवः केशवः स्वयं घनघृणानिधिर्गुणगणेन गोपायति। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः।